స్టార్ట్ చేయండి మా. చెప్పు నీ ఇంట్రొడక్షన్ చెప్పు. అందరికీ నమస్కారం. నా పేరు శరధృతి. మా అమ్మగారి పేరు ప్రసన్న. మా నాన్నగారి పేరు మనోహర్. మా గురువు గారి పేరు సుధావాణి గారు. నేను ఇప్పుడు 5వ మాడ్యూల్ టెస్ట్ ఇవ్వబోతున్నాను. ఓకే. క్లైబ్యం మాస్మగమః పార్థ. क्लैब्यमास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं साङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रतिक्तान् न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः देहि कार्पण्यदोषोप नित्यमवध्योऽयम्. देहि नित्यमवध्योऽयम्. देहे नित्यमवध्योऽयं देहे सर्वस्य भारत। करेक्टे. देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अततोऽथ भोगैश्वर्यप्रसक्तानाम्. भोगैश्वर्यप्रसक्तानाम्. भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मावान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यदा संहरते कर्मण्येवाधिकार चायम्. यथा संहरते छायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तः महाभूतान्यहङ्कारः. महाभूतान्यहङ्कारः महाभूतान्यहङ्कारः. ఏ చాప్టర్? 13th chapter చెప్పు. महाभूतान्यहङ्कारः बुद्धिरव्यक्त. महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं सङ्गातश्चेतना धृतिः सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते మళ్ళీ अ, చెప్పు. ఇచ్చా इच्छा ద్వేషస్సు. द्वेषः दुःखं सङ्गातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रधारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु సమం ध्यायते పశ్యన్ హి विषया సర్వత్ర. समं पश्यन् हि सर्वत्र अ,
समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो यान्ति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानं अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादि निर्मानमोहाजितसङ्गदोषाः निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्तः सुखदुःखसङ्गैः गच्छन्त्यमूढाः पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनश्शस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्य चेतसः यदा विद्युगतं यज्ञदानतपः कर्म यज्ञदानतपः कर्म यज्ञदानतपः कर्म न त्याज्यं यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यनीति मे पार्थ निश्चयनं मतमुत्तमं नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहतस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसन्त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागस्सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो बुद्धेर्भेदं धृतेश्चैव भूतेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानानशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च यावेति बुद्धिः सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तामसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ सात्विकी श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् స్వధర్మే స్వభావ మళ్ళీ ఇంకొకసారి చెప్తా శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వభావ నియతం కర్మ కుర్వం నాప్నోతి కిల్బిషం సహజం కర్మ కౌంతేయ సదోషమపి న త్యజేత్ సర్వారంభా హి దోషేణ ధూమేనాగ్నిరివావృతః అసక్త బుద్ధిః సర్వత్ర చితాత్మా విగత స్పృహః నైష్కర్మ్య సిద్ధిం పరమం
सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समसेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या मन्मना विशुद्धया भव युक्ता मद्भक्तः मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैशसि सत्यं ते प्रतिजाने प्रियोऽसि मे स्वधर्मं सर्वधर्मपरित्यज्य मामेकं शरणं सर्वधर्मान् व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रवे वाच्यं न च मां योऽभ्यसूयति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि तच्च अध्यैष्यते च य इमम् तच्च संस्मृत्य संस्मृत्य तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृत्स्नः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो बुद्धिः ध्रुवनीतिर्मतिर्मम ॐ तत्सदिति श्रीमन्महाभारते शतसाहस्रिकायां संहितायां वैयासिक्यां श्रीमद्भीष्मपर्वणे श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। ఒకసారి బుద్ధేర్భేదం శ్లోకం చెప్పమ్మా 18th లో 29th बुद्धेर्भेदं श्रेष्ठैव गुणतस्त्रिविधं शृणु प्रोच्यमानानशेषेण ప్రోచ్యమానాన కాదు ప్రోచ్యమానమశేషేణ ఓకే నోట్ చేసుకో ఇక్కడ ఇది తర్వాత 48 లో కూడా అలాగే సహజం కర్మ కౌంతేయ చెప్పు सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृतः वावृताः ధూమేన sorry వివావృతాహ ఓకే నువ్వే కరెక్ట్ చేసుకున్నావు 66 లో కూడా ఒకసారి మళ్ళీ చెప్పు సర్వధర్మాన్ सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः ఓకే నెక్స్ట్ శ్లోకం కూడా చెప్పు కంటిన్యూ इदं చెప్పు तेन तपस्काय न भक्ताय कदाचन न चाशुश्रवे वाच्यम् నచా इदं శుశ్రూషవే न चाशुश्रूषवे वाच्यम् అక్కడ శోశ్రో పక్క పక్కన మళ్ళీ షా వచ్చింది మూడు సిమిలర్ సౌండింగ్ కాబట్టి నువ్వు మిక్స్ చేసేస్తున్నావు అయితే స్లోగా చెప్తే నచా శుశ్రూషవే వాచ్యం నచ మామ్యోభ్య సూయతి అది ప్రాక్టీస్ చేసుకో లాస్ట్ శ్లోకం చెప్పు यत्र योगेश्वरः యంత్ర कृत्स्नः కాదమ్మా ఎత్ర ఎత్ర यत्र యోగేశ్వర కంటిన్యూ చేయి यत्र योगेश्वरः कृत्स्नः यत्र पार्थो కృష్ణ धनुर्धरः కృష్ణ అని అంటున్నావా కృత్స్న అంటున్నావా कृत्स्नः కృత్స్న కాదు కదా కృష్ణ కదా ఎత్ర యోగేశ్వరः కృష్ణः ఎత్ర పార్థో ధనుర్ధరः తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతిర్మమ అంటే ఎక్కడైతే యోగేశ్వరుడైన కృష్ణుడు పార్థుడు ధనుర్ధరుడైన పార్థుడు అంటే అర్జునుడు ఉంటారో అక్కడ విజయం ఉంటుంది అని చెప్తున్నారు సో ఎత్ర అంటే ఎక్కడైతే యోగేశ్వర కృష్ణ ఎక్కడైతే యోగేశ్వరుడైన కృష్ణుడు ఎత్ర పార్థో ధనుర్ధర ఎక్కడైతే అర్జునుడు ఉంటారో ధనుర్ధరుడు అంటే అర్జునుడు కదా సో అక్కడ తత్ర శ్రీర్ విజయో భూతి ఎత్ర అంటే ఎక్కడైతే తత్ర అయితే అక్కడ సో ఎక్కడైతే వాళ్ళిద్దరూ ఉంటారో విజయం ఉంటుంది అని చెప్తున్నారు సో నువ్వు యంత్ర అన్నావు అనుకో మీనింగ్ మారిపోతుంది ఓకే సో కొద్దిగా స్పెల్లింగ్ మిస్టేక్స్ రాకుండా చెప్పాలి బికాజ్ మీనింగ్ మారిపోతుంది అండ్ అది మనం చదివిన దానికి పుణ్యము అది పక్కన పెడితే అనవసరంగా మనం మిస్టేక్స్ చెప్పిన వాళ్ళం అవుతాం సో జాగ్రత్తగా ఆడియోస్ విని చదువుకో ప్రాక్టీస్ చేసుకో మిగతా చాప్టర్స్ బాగానే ఉన్నాయి 18th ఇంకొంచెం ప్రాక్టీస్ చేయి సరేనా ఓకే నాన్న ఓకే బాగుంది
కంటిన్యూ. సరే బాయ్. ఓకే అమ్మా.